बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। श्री मैत्रेय जी महाराज की जय। श्रीमद्भागवते चतुर्थ स्कंधे अथ चतुर्दशो अध्यायः। श्री मैत्रेय उवाच। भृगवादयस्ते मुनयो लोकानां क्षेमदर्शिनः गुप्तर्यसति वै नृणां पश्यन्तः पशुशाम्यतां वीरमातर्मा आहूय सुनीतां ब्रह्मवादिनः प्रकृत्यसम्मतं वेनम् अभ्यसिञ्चन् पतिं भुवः श्रुत्वा नृपासङ्गतं वेनमत्युग्रशासनं निलिल्युर्दस्यवः सद्यः सर्पस्त्रस्ता इवाखवः स आरूढनृपस्थान् उन्नभोष्टविभूतिभिः अवमेने महाभागान् स्तब्धः सम्भावितः स्वतः एवं मदान्ध उत्सिक्तो निरङ्कुश इव द्वीपः पर्यटन् रथमास्थाय कम्पयन्निव रोदसी नयष्टव्यं न दातव्यं न होतव्यं द्विजाः क्वचित् इति न्यवारयद्धर्मं भीरीघोषेण सर्वशः वेनस्यावेक्ष मुनयो दुर्वृत्तस्य विचेष्टितं विमृश्य लोकव्यसनं कृपयोचुः स्म सत्रिणः अहो उभयतः प्राप्तं लोकस्य व्यसनं महत् दारुण्युभयतो दीप्त एव तस्करपालयोः अराजकभयादेश कृतो राजातदर्हणः ततोऽप्यासीत् भयं त्वद्ये कथं स्यात् स्वस्ति देहिनाम् अहिरिव पयः पोषः पोषे कस्याप्यनर्थभृत् वेनः प्रकृत्यैव खलः सुनीता गर्भसम्भवः निरूपितः प्रजापालः सजिघां सति वै प्रजाः तथापि सान्त्वये मामुं नास्मान् तत्पातकं स्पृशेत् तद्विद् द्वद्भिर्षद्व्रतो वेनोऽस्माभिः कृतो नृपः सान्वितो यदि नो वाचं न गृहीष्यत धर्मकृत लोकधिक्कारसन्दग्धं दहेष्यामः स्वतेजसा एव मध्यवसायैनं मुनयो गूढमन्यवः उपव्रज्या ब्रुवन् वेनं सान्त्वयित्वा च सामभिः। श्री मुनयः ऊचुः। नृपवर्य निबोधयितद्यत्ते विज्ञापयाम भो आयुः श्रीवल्कीर्तीनां तौ तात विवर्धनं धर्म आचरति पुंसां वाङ्मनः कार्ये बुद्धिभिः लोकान् विशोकान् वितरत्यतान् अन्त्यं शृङ्गिरां सते मां विनशेद् द्वीर सते साते मा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिर् ऐश्वर्यादवरोहते राजन्न साध्वमातेभ्यश्चौरादेभ्यः प्रजा नृपः रक्षन् यथा बलिं गृह्णन् इह प्रेत्य च मोदते यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपुरुषः युज्यते स्वेन धर्मेण जनैर्वर्णाश्रमान्वितैः तस्य रागो महाभाग भगवान् भूतभावनः परितुष्यति विश्वात्मा तिष्ठतो निजशासने तस्मिंस्तुष्टे किं प्राप्यं
जगतामीश्वरेश्वरे लोकाः सपाला ये तस्मै हरन्ति बलिमादृताः तं सर्वलोकामर्यज्ञसंग्रहं त्रयीमयं द्रव्यमयं तपोमयं यज्ञै विचित्रैर्यजतो भवायते राजन् स्वदेशाननुरोधधूर्महसि यज्ञेनयुष्मद्विषिते द्विजातिभिर्वितायमानेन सुराः कलाहरेः सृष्टाः सुतुष्टाः प्रदिशन्ति वाञ्छितं तद्धेलनं नार्हसि वीरचेष्टितुं वेन उवाच वालिसावते यूयं वा अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं पतिमुपाश्रिते अवजानत्यमी मूढा नृपरूपिणमीश्वरं नानुविन्दन्ति ते भद्रम् इहलोके परत्र च को यज्ञपुरुषो नाम यत्र वो भक्तिरीदृशी भर्तृस्नेहविदुराणां यथा जारे कुयोषितां विष्णुर्विरिञ्चो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्यो धनदाः सोमः क्षितिरग्निर्पाम्पतिः एते चान्ये च विबुधाः प्रभवो वर्षापयोः देहे भवन्ति नृपतेः सर्वदेवमयो नृपः तस्मान्मां कर्मभिर्विप्रा यजध्वं गतमत्सराः बलिं च मह्यं हरत मत्तोऽन्यः कोऽग्रभुक् पुमान् श्री मैत्रेय उवाच इत्थं विपर्ययमतिः पापीयानोत्पथं गतः आनुनीयमानस्तद्याञ्चाम्ना चक्रे भ्रष्टमङ्गलाः इति ते सत्कृतास्तेन द्विजाः पण्डितमानिना भग्नायां भव्ययाञ्चायां तस्मै विदुरचुक्रुधुः हन्यतामेष पापः प्रकृतिदारुणः जीवज्जगत्सावासु कुरुते भस्मसात् ध्रुवं नायर्महत्यसद्व्रतो नरदेववरासनम् एधि यज्ञपतिं विष्णुं विनिन्दत्यन्पत्रपः को वैनं परिचक्षेति वेन मे कुमृते शुभं प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः इत्थं व्यवसिता हन्तुं ऋषयो रूढमन्यवः निजघ्नुर्हुङ्कृतैर्वेनं हतमच्युतनिन्दया ऋषिभिः स्वाश्रं पदं गते पुत्रकलेवरं सुनीता पालयामास विद्यायोगेन शोचिते एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुताः भूत्वाग्नीन् सत्कथाश्चक्रुः उपविष्टाः सरेतटे वीक्षयोत्थितांस्तदोत्पातानाहुर्लोकभयङ्करान् अप्यभद्रं नाथाय दस्युभ्यो न भवेद्भुवः एवं रसन्त ऋषयो तावतां सर्वतो दिशं पांशुः समुत्थितो भूरिश्चोराणामभिलुम्पतां तदुपद्रवमाज्ञाय लोकस्य वशुलुम्पतां भर्तयोर्परते तस्मिन् न न्यून्यं च जिघांसतां चोरप्रायं जनपदं हीनसत्त्वं राजकं लोकान्नावारयन् शक्ता
भवता अपि तद्दोषदर्शिनः ब्राह्मणाः सन्दृक्शान्तो दीनानां समुपेक्षकः श्रवते ब्रह्म तस्यापि भिन्नभाण्डात्पयो यथा नाङ्गस्य वंशो राजर्षेर्एष संस्थातुमर्हति अमोघवीर्या हि नृपा वंशेऽस्मिन् केशवाश्रयाः विनिश्चयत्यैव मृषयो विपन्नस्य महीपतेः ममन्थुरुरुं तरसा तत्रासीद्बाहुको नरः काककृष्णोऽतिह्रस्वाङ्गो ह्रस्वबाहुर्महाहनुः ह्रस्वपान्निम्ननासाग्रो रक्ताच्छस्ताम्रमूर्धजः तं तु ते वनतं दीनं किं करोमीति वादिनं निषीदेत्य ब्रुवंस्तात् सनिषादस्ततोऽभवत् तस्य वंश्यास्तु नैषादा गिरिकाननगोचराः एनाहरज्जायमानो बेन कल्मषमुल्बणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते निषादोत्पत्तिर्नाम चतुर्दशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ पंचदशोऽध्यायः। श्रीमैत्रेय उवाच अथ तस्य पुनर्विप्रैर्पुत्रस्य महीपते बाहुभ्यां मध्यमानाभ्यां मिथुनं सम्पद्यत तद् दृष्ट्वा मिथुनं जातं ऋषयो ब्रह्मवादिनः ऊचुः परं सन्तुष्टा विदित्वा भगवत्कलां। ऋषयः ऊचु एष विष्णुर्भगवतः कला भुवनपालिनी इयं च लक्ष्म्या सम्भूतिः पुरुषस्यानुपायनी अयं तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाराजो भविष्यति पृथुश्रवाः इयं चासुदेति देवी गुणभूषणभूषणा अर्चिर्नाम वरारोहा प्रथमेवावरुन्धते एष साक्षाद्धरेरंसो जातो लोकरिरक्षया इयं च तत्परा हि श्रीरनुज गेन पायिनी। श्रीमैत्रेय उवाच प्रशंसति स्म तां विप्रां गन्धर्वप्रवरा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यति स्वः स्त्रियः शङ्खतूर्यमृदङ्गाद्याः निदुर्दुन्दुभयो दिविः तत्र सर्व उपजगमुर्देवर्षि पितॄणां गणाः ब्रह्मा जगद्गुरुर्देवैः सहाश्रित्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गदाभृतः पादयोररविन्दं च तं वै मेने हरेः कलां यस्या प्रतिहतं चक्रम् अंशः सा परमेष्ठिनः तस्याभिषेक आरब्धो ब्राह्मणैर्ब्रह्मवादिभिः अभिषेचनिकान्यस इस्मै आजहुरु जनु सर्वतो जनाः सरितसमुद्रा गिरयो नागा गावः खगा मृगाः द्यौः क्षितिः सर्वभूतानि समाजहुरुपायनं सोऽभिषिक्तो महाराजा सुवासः साध्वलङ्कृतः पत्न्यार्चिसालङ्कृतया विरेजेऽग्निरिपापराः तस्मै जहार धनदो हेमं वीरवराशनं वरुणः सलिलस्रावमात् पत्रं शशिप्रभं वायुश्च बालव्ये
वायुश्च बालव्यजने धर्मः कीर्तिमयीं सृजम् इन्द्रः किरीटमुत्कृष्टं दण्डं संयमनं यमः ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमं हरिः सुदर्शनं चक्रं व्याहतां श्रियं दशचन्द्रमसिं रुद्रः शतचन्द्रं तथाम्बिका सोमो मृतमयानश्वास त्वष्टारूपाश्रयं रथम् अग्निराजगवं चापं सूर्यो रश्मिमया निशून् भूः पादुके योगमय्यौध्योः पुष्पावलिमन्वहं नाट्यं सुगीतं वादित्रम् अन्तर्धानं च खेचराः ऋषयश्चाशिषः सत्याः समुद्राः शङ्खमात्रं सिन्धवः पर्वता नद्यो रथवीथिर्महात्मनः सूतो अथ मागधो बन्दी तं स्तोतुमुक्तस्थिरे स्थावकांस्तानभिप्रेत्य पृथुर्वैन्यः प्रतापवान् मेघनिह्रादया वाचा प्रहसन्निदम् अब्रवीत्। श्री पृथुर्वाच भोः सूते हे मागध सौम्ये वन्दिल लोके अधुना स्पष्टगुणस्य मे स्यात् किमाश्रयो मे स्तव एष योज्यतां मामभ्यभुवन् वितता गिरो वः तस्मात् परोक्षेष्मदुपश्रुतान्यलं करिष्यथे स्तोत्रं पीचवाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः महद्गुणानात्मनि कर्तुमीशः कः स्थावकैः स्थावयते शतोऽपि तेष्या भविष्यन्ति विप्रलब्धो जनाः कुमतेर्न वेद प्रभवो ह्यात्मनः स्तोत्रं जुगुप्सन्त्यपि विश्रुताः ह्रीमन्तः परमोदाराः पौरुषं वा विगर्हितं वयं त्वविदिता लोके सूताद्यापि भगीमभिः कर्मभिः कथमात्मानं गापयिष्याम बालवत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे पृथुश्चरिते पंचदशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ षोडशोऽध्यायः। मैत्रेय उवाच इति ब्रुवाणं नृपतिगायका मुनिचोदिताः तुष्टमनसस्तद्वा तद्वागमृतसेवया नालम्बयं ते महिमानुवर्णने यो देववर्योऽवततार मायया नालम्बयं ते महिमानुवर्णने यो देववर्योऽवततार मायया वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रमूर्ध्याः अथाप्युदारश्रवसः पृथोर्हरेः कलावतारस्य कथा मृदादृता यथोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं वितन्महि एष धर्मभृतां श्रेष्ठो लोकं धर्मेऽनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिपन्थिनाम् एष वै लोकपालानां बिभर्त्येकस्तनौ तनुः काले काले यथा भागं लोकयोरुभयोर्हितं वसुकाल उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः
तितिक्षतिक्रमं वैन्ये उपर्याक्रमतामपि भूतानां करुणः शश्वत् आर्तानां चितिवृत्तिमान् देववर्षत्यसौ देवो नरदेववपुर्हरिः कृच्छ्रप्राणाः प्रजाहेष रक्षिष्यत्यज सेन्द्रवत् आप्याययत्सौ लोकं वदनामृतमूर्तिना सानुरागावलोकेन विशदस्मितचारुणा अव्यक्तवर्त्मैः निगूढकार्यो गम्भीरवेदा उपगुप्तवेत्ताः अनन्तमहात्म्यगुणैकधामा प्रथुः प्रचेता इव संवृतात्मा दुरासदो दुर्विषः आसन्नोऽपि विदुरवत् नैवाभिभवितुं शक्यो वेनारण्योत्थितो नलः अन्तर्बहिश्च भूतानां पश्यन् कर्माणि वारणैः उदासीन इवाध्यक्षो वायुरात्मेव देहिनाम् नादण्ड्यं दण्डयत्येष सुतमात्मदुषामपि दण्डयत्यात्मजमपि दण्डयं धर्मपथे स्थितः अस्या प्रतिहतं चक्रं प्रथो रामानशाचलात् वर्तते भगवानर्को यावत्पति गोगणैः रजयिष्यति यल्लोकमयम् आत्मविचेष्टितैः अथामुमाहुराजानं मनोरञ्जनकैः प्रजाः दृढव्रताः सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्यः सर्वभूतानां मानदो दीनवत्सलः मातृभक्तिः परस्त्रीषु पत्न्यामर्ध इवात्मनः प्रजासु पितृवत् स्निग्धः किङ्करो ब्रह्मवादिनां देहिनामात्मवत् प्रेष्ठः सुहृदां नन्दिवर्धनः मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिर्साधुषु अयं तु साक्षाद् भगवान् त्रयधीशः कूटस्थ आत्मा कलयावतीर्णः यस्मिन् विद्यारचितं निरर्थकं पश्यन्ति नानात्वमपि प्रतीतम् अयं भुवो मण्डलमोदयाद्रे गुप्तैकवीरो नरदेवनाथः आस्थाय जैत्रं रथमात्रचापा पर्यस्यते दक्षिणतो यथार्कः अस्मै नृपालाः किल तत्र बलिं हरिष्यन्ति सलोकपालाः मन्यन्ते येषां स्त्री आदिराजं चक्रायुधं तद्यश उद्धरन्त्यः अयं महीं गां दुदुहेधिराजः प्रजापतिर्वृत्तिकरः प्रजानां यो लीलयाद्रीन् स्वसरासकोट्या भिन्दन् समां गां करोध्यथेन्द्रः विस्फुर्जयन्नाजगवं धनुः स्वयं यदाचरत्क्षमामविसह्यमाजौ तदा निलित्स्युर्दिशि देशे सन्तो लाङ्गूलमुद्यम्य यथा मृगेन्द्रः एषोऽश्वमेधा सतमाजहार सरस्वती प्रादुर्भावि यत्र आहारसिद्ध्यस्य हयं पुरन्दरः शतक्रतुश्चर्मे वर्तमाने एष स्वसदमोपवने समेत्य सनत्कुमारं भगवन्तमेकम् आराध्य भक्त्या लभतामलं तज्ज्ञानं यतो ब्रह्म परं विदन्ति तत्र गिरिस्तास्ता इति वे श्रुतविक्रमः शोष्यत्यां
आत्म आश्रिता गाथाः पृथुपराक्रमः दिशो विजेत्या प्रतिरोधचक्रा स्वतेजसोत्पाटितलोकशल्या सुरासुरेन्द्रैरुपगीयमान महानुभावो भविता पतिर्भुवः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे षोडशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।